नमो नमः मम नाम विश्वास इति अद्यतन चलचित्रस्य इदानीन्तन चलचित्रस्य विषयः एषः वेबकैम उपयोगेन लिनक्स मध्ये चलचित्र सृष्टि कथं करणीयं तदर्थं कस्य उपकरणस्य उपयोगः श्रेष्ठ इत्येषः विषयः अद्यतनम् इदानीन्तनम् अत्र तु अहं पूर्वं किं कृतवान् किं प्रयोगं कृतवान् इति प्रथमं वदामि प्रथमम् अहं youtube.com इत्यत्र गत्वा अहं चलच्चित्रं सृजितवान् तत्र बहु सुलभमस्ति अप्लोड् इति दमितव्यं तदनन्तरं रेकार्ड् फ्रम् वेब्कैम् इति दमितव्यं तस्मात् चलच्चित्रग्रहणं भवति तत् ह्यः तत् कृतवान् तत् सफलमेव आसीत् परन्तु अद्य तदेव मार्गम् उपयोक्तुम् अहं यतितवान् परन्तु किमभवत् असफलता जाता कीदृशा असफलता चलच्चित्रस्य रक्षणं तु अभवत् परन्तु तेन सह किञ्चित् विद्युद्ध्वनेः अपि रक्षणम् अभवत् इत्युक्ते क्रैक्लिंग अथवा स्टैटिक इति वदन्ति खलु यदा यदा अहं वदामि तदा स्टैटिक अपि आसीत् इति विद्युद्ध्वनिः अपि आसीत् तद् निवारणमहम् अनेकविधं प्रयत्नं कृतवान् उदाहरणाय मम पङ्खायाः निर्ज्वालनं मम ध्वनिवर्धकस्य निर्ज्वालनं बाहिर्गमनं परन्तु कोऽपि प्रयोजन एव नासीत् अतः चिन्तितवान् अन्यः उत्तरः मार्गः भवेत् इति अतः अन्यं प्रयोगम् अहं स्मृतवान् प्रथमम् इत्युक्ते वस्तुतः प्रथमं न पूर्वम् अहं चीज् वेब् केम् स्टूडियो इति कश्चन उपकरणस्य उपयोगं प्रयतितवान् परन्तु तत्र किमभवत् तत्र सः तदुपकरणम् अस्थिरमासीत् पुनः पुनः अस्थैर्यम् अगच्छत् आसीत् पुनः पुनः इत्युक्ते पुनः पुनः हेङ्ग् प्रोग्राम् हेङ्ग् भवत् आसीत् अतः अहं चिन्तितवान् तथा कण्ट्रोल्स् अपि इत्युक्ते नियन्त्रकाः अपि तादृशाः सुलभेनैव उपयोग्याः न आसन् अतः अहं किं कृतवान् पुनः अन्वेषणं कृतवान् अन्वेषणं तत्पूर्वम् अन्यं प्रयोगम् आसीत् तदपि वदामि मम आण्ड्राय्ड् दूरवाण्या अहं किञ्चित् रेकार्ड् कर्तुं प्रयतितवान् चलच्चित्ररक्षणं प्रयतितवान् तत्तु सफलमेव आसीत् परन्तु तत्र एषा निराशा आसीत् यत् ध्वनिस्तरः अधः एव अस्ति उपरि नीतुं न शक्नोमि इति मम निराशा आसीत् तस्मिन् मार्गे अतः अद्य इतोपि श्रेष्ठतरम् उत्तरम् अन्वेषितव्यम् उपकरणम् इति कृत्वा अहम् अद्य गूगल् गत्वा अन्वेषितवान् तत्र प्राप्तवान् कश्चन अन्यस्य चलच्चित्रकर्तुः चलच्चित्रम् अहं प्राप्तवान् गूगल् माध्यमेन तत्र सः उक्तवान् तस्य अनुभवे चीज् अपेक्षया GUVC वीडियो इति उपकरणं श्रेष्ठम् इति तस्य अभिप्रायं सः उक्तवान् सः निरूपितवान् अपि किं किं कर्तुं शक्नुमः तत्र इति सः बहु सम्यग् रीत्या निरूपितवान् अहं तु सन्तुष्टः जातः अतः अहं प्रयोगं कृतवान् मम मतः अपि एतत् बहु उत्तमम् अस्ति इति मम अभिप्रायः अहं किं कृतवान् अस्मिन् प्रयोगे इदानीमेव प्रयोगं करोमि बहु विशेष प्रभावान् भावयितुं शक्नोमि अस्मिन् चलच्चित्रे उदाहरणाय एतत् दर्पणम् इत्युच्यते मिररिङ्ग् तदनन्तरम् एतत् परिवर्तनम् इत्युच्यते
inversion. Tadanantaram etat nyunikaranam ityuchyate negative. Tadanantaram etat krishnashvetikaranam ityuchyate mono. Tadanantaram etat chitrasya chinna chinna karanam ityuchyate cheda ityuchyate pieces effect iti. Tadanantaram dvanikrute api kinchit prabhavan bhavayitum shaknomi chalat-chitre. Kim kartum shaknomi etat iti dvani yesha prati dvani iti uchyate echo. Tadanantaram etat aneka dvani iti uchyate reverberation. Evam etat sarvam kartum shakyate. Atah aham prasanna asmi. Bhavan bhavantah api upayoktum shaknuvanti ye tatra ubuntu upayoktarah uta linux upayoktarah santi te tat upayoktum shaknuvanti atra aham idani etat chalachitram sthagayami dhanyavadah.